अष्टमोऽध्यायः ध्यानम्। ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्तम् अणिमादिभिरावृतामयूकैरहमित्येव विभावये भवानीम्। ॐ ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु ससैन्येषु क्षयितेष्वसुरेश्वरः तथा कोपपराधीन चेताः शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः अद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः कम्बूणां चतुरशीतिर्निर्यान्तु स्वबलैर्वृताः कोटिवीर्याणि 50 कुलानि वै 100 कुलानि धौम्राणां निर्गच्छन्तु ममाज्ञया कालका दौर्वृता मौर्याः कालकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम इत्ताज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्यसहस्रैर्बहुभिर्वृतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमधिभीषणम् ज्यास्वनैः पूरयामास धरणी गगनान्तरम् ततः सिंहो महानादमतीव कृतवान् नृप घण्टास्वनेन तन्नादमम्बिका चोपबृंहयत् धनुर्ज्या सिंहकण्ठानां नादा पूरितदिङ्मुखा निनादैर्भीषणैर्काली जिज्ञे विस्तारितानना तं निनादमुपश्रुत्य दैत्यसैन्यश्चतुर्दिशम् देवी सिंहस्तथा काली सरोषैः परिवारिताः एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषाम् भवायामरसिंहानमतिवीर्यबलान्विताः ब्रह्मेश गुहविष्णूनां तथैन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तत्रूपैश्चण्डिकां ययुः यस्य देवस्य यद्रूपं यथा भूषणवाहनम् तद्वदेव हि तत्शक्तिरसुरान् योद्धुमाययौ हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः आयाता ब्राह्मणः शक्ति ब्रह्माणि सापि धीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययौ दैत्यानम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदा शार्ङ्गं खड्गहस्ताभ्युपाययौ यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिः साप्याययौ तत्र वाराहीं बिभ्रतीं तनुम् नारसिंहे नृसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र सडाक्षेप क्षिप्तनक्षत्रसंहतिः वज्रहस्ता तथैवैन्द्री गजराजोपरि स्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा ततः परिवृतस्ताभिरीशानो देवशक्तिभिः हन्यन्तामशुरा शीघ्रं मम प्रीत्याह चण्डिकाम् ततो देवी शरीरात्तु
विनिष्क्रान्तादिभीषणा चण्डिका शक्तिरद्युग्र शिवा शतविनादिनी सा च धूम्रजडिलमीशानमपराजिता धूतं त्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवावति गर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः यूयं प्रयात पातालं यदि जीवितमुत्मिच्छथ बलावले पातदचेत् भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तो मच्चिवाः पिशिते नवः यतो नियुक्तो दौत्येन तया देव्या शिवः स्वयं शिवदूतीति लोकेऽस्मिन् ततः सा ख्यातिमागता तेऽपि श्रुत्वा वचो देव्याः शर्वाख्यातं महासुराः अमर्षापूरिता जग्मुर्यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रे शरशक्त्युष्टिवृष्टिभिः ववर्षुरुद्धतामर्षास्तां देवीममरारयः सा च तान् प्रहितान् बाणान् शूलशक्तिपरश्वधान् चिच्चेदलीलयात्मादधनुर्मुक्तैर्महेषुभिः तस्याग्रतस्तथा काली शूलपादविदारितान् कट्वाङ्गपोदिदांश्चारिन् कुर्वती व्यचरत्तदा कमण्डलुजलाक्षेप हत वीर्यान् हतौजसः ब्रह्माणि चाकरोच्चत्रून् येन स्म धावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान् जगान कौमारी तथा शक्त्यधिकोपना ऐन्द्रीकुलिशपातेन शतशो दैत्यदानवाः पेतुर्विदारिताः पृथ्व्यां रुधिरौगप्रवर्षिणः तुण्डप्रहारविध्वस्ता दंष्ट्राग्रक्षदवक्षसः वाराहमूर्त्यान्यवदंश्चक्रेण च विदारिताः नखैर्विदारितांश्चान्यान् भक्षयन्ती महासुरान् नारसिंही च चाराजौ नादा पूर्णदिगम्बरा चण्डट्टहासैरसुराः शिवधूत्यभिदूषिताः पेतुः पृथिव्यां पतितांस्तां च कातादसा तदा इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाभ्युपायैर्विविधैर्नेषुर्देवारिसैनिकाः पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतस्यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तथासुरः युधे च गदापाणिरिन्द्रशक्त्या महासुरः ततश्चैन्द्रिस्ववज्रेण रक्तबीजमताडयत् कुलिशेनाहतस्याशु बहुः शुस्रावशोणितम् समुत्तस्तु ततो योधास्तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीराद् रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः ते चाभियुयुधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिर्यद्युग्रशस्त्रपातादिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यदा बवाह रक्तं पुरुषास्ततो जाताः सहस्रशः
वैष्णवी समरे चैनं चक्रेणाभिजगानः गदया ताडयामास ऐन्द्रितमसुरेश्वरम् वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जगान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् स चाभिगदया दैत्यः सर्वा एवाहनत्पृथक् मातृकोपसमाविष्टो रक्तबीजो महासुरः तस्या हतस्य बहुधा शक्तिशूलादिभिर्भुवि पपादयो वै रक्तौगस्तेनासञ्चतशोऽसुराः तैश्चासुरासुरसम्बोधैरसुरैः सकलं जगद् व्याप्तमासीत् ततो देवा भयमाजग्मुरुत्तमम् तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु मच्छस्त्रपादसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतीच त्वं वक्त्रेणानेन वेगिना भक्षयन्ति चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यश्चीनरक्त्यो गमिष्यति भक्ष्यमानास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजगानदम् मुखेन काली जगृहे रक्तबीजस्य शोणितम् तथा सा वाजघानाथ गदया तत्र चण्डिकाम् न चास्या वेदनां चक्रे गदापादोल्पिकामपि तस्या हतस्य देहात्तु बहु शुश्रावशोणितम् यदस्तदस्तद्भक्त्रेण चामुण्डा सम्प्रतीचति मुखे समुद्गता येस्या रक्तपादान् महासुराः तांश्चकाताद चामुण्डा पपौ तस्य च शोणितम् देवी शूलेन वज्रेण बाणैरसिभिरुष्टुभिः जगान रक्तबीजं तं चामुण्डापीतशोणितम् सपपादमहीपृष्ठे शस्त्रसङ्गसमाहतः नीरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षमधुलम् अवापुस्त्रिदशा नृप तेषां मातृगणो जातो ननर्धाशृङ्मदोद्धतः ॐ इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये रक्तबीजवधो नाम 8मोऽध्यायः।